श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवम् यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदाम्बुजयुग्मरुक्म व्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। भूतं सरश्च महदाह्वय भट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्ताङ्घ्रिरेणुपरकाल इतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम्। ॐ भगवन्नारायणाभिमतानुरूपस्वरूपरूपगुणविभव ऐश्वर्यशीलाद्यनवधिकातिशय असङ्ख्येयकल्याणगुणगणां पद्मवनालयां भगवतीं श्रियं देवीं नित्यानपायिनीं निरवध्यां देवदेवदिव्यमहिषीम् अखिलजगन्मातरम् अस्मन्मातरम् अशरण्यशरण्याम् अनन्यशरणः शरणमहं प्रपद्ये। निन्दिताचारकरणं निवृत्तं कृत्यकर्मणः पापीयां सममर्यादं पाहि मां वरदप्रभो। त्वमेव माता च पिता त्वमेव बन्धुश्च गुरुस्त्वमेव त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। काश्यपान्वयसञ्जातं कल्याणगुणसागरं काङ्क्षितार्थप्रदं वन्दे कृष्णमार्यं गुरूत्तमम्। वेदान्तद्वयतत्त्वज्ञं मन्त्रमन्त्रार्थदं गुरुं श्रीमन्नारायणाचार्य रामानुजयतिं भजे। उत्तराभाद्रनक्षत्रे श्रावणे सौम्यवत्सरे आविरासीद् गुरुश्रीमन्नारायणयतीश्वरः। दुर्मुख्यब्दे तौळिशुक्लप्रथमे स्वातिभे शुभे प्रादुर्भूतं गुरुं वन्दे श्रीमन्नारायणं मुनिम्। नारायणार्येति शेखरपादभक्तं गोपालदेशिकपराप्तसमस्तबोधं श्रीजानकीशचरणार्पितमानसाब्जं नारायणार्येति वर्यमहं प्रपद्ये। काश्यपान्वयसञ्जातं नारायणपदाश्रितं श्रीमन्नारायणं वन्दे यतीश्वरश्रियाजुषम्। श्रीमन्नारायण रामानुजयतिभ्यो नमः। अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीपराङ्कुशदासाय नमः। श्रीमद्यामुनमुनये नमः। श्रीराममिश्राय नमः। श्रीपुण्डरीकाक्षाय नमः। श्रीमन्नाथमुनये नमः। श्रीमते षट्गोपाय नमः। श्रीमते विश्वक्सेनाय नमः। श्रियै नमः। श्रीधराय नमः। अस्मद्देशिकम् अस्मदीयपरमाचार्यानशेषान् गुरून् श्रीमन्लक्ष्मणयोगिपुङ्गवमहापूर्णौ मुनिं यामुनम् रामं पद्मविलोचनं मुनिवरं नाथं शतद्वेषिणं
శేనేశం శ్రియమిందిరా సహచరం నారాయణం సంశ్రయే. తిరుమంత్రం ఇక్కడ చెప్పుకోండి. కొన్నిసార్లు ఇంత లెక్కక్కర్లేదు. తర్వాత ద్వయమంత్రం, ఆ తర్వాత చరమ శ్లోకం. ద్వయమంత్రం శ్రీమన్నారాయణ చరణౌ శరణం ప్రపద్యే శ్రీమతే నారాయణాయ నమః. శ్రీమన్నారాయణ చరణౌ శరణం ప్రపద్యే శ్రీమతే నారాయణాయ నమః. చరమ శ్లోకం. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వా సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. ఇప్పుడు ఇందాక తీర్థగడిని తాకించినటువంటి శ్రీపాద తీర్థం, దాన్ని 2 సార్లు స్వీకరిస్తారు. ఆ తర్వాత ఈ తిరువడిని పైన ఉండే గుడ్డని తీసి భద్రపరచుకోండి. అడియేన్ పేరు చెప్పుకొని చివర రామానుజదాసన్ అని చెప్పుకోవాలి. రామానుజదాస. స్త్రీలైతే రామానుజదాసి అని చెప్పుకుంటారు.